నారాయణీయం దశకం 92. వేదై సర్వాణి కర్మాణ్య ఫలపరతయా వర్ణితానీతి బుద్ధ్వా తాని త్వయర్పితాన్యేవ హి సమనుచరన్యాని నైష్కర్మ్యమీశా మా భూద్వేदैर्निषिद्धे कुहचिदपि मनः कर्म वाचां प्रवृत्तिः दुर्वर्जं चेदवाप्तं तदपि खलु भवत्यर्पये चित्प्रकाशे यस्त्वन्यः कर्मयोगस्तव भजनमयस्तत्र चाभीष्टमूर्तिं हृद्यां सत्त्वैकरूपं दृशति हृदि मृद्विक्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैरपि च विरचितैः शक्तितो भक्तिपूतैः नित्यं वर्यां सपर्यां विविधदयि विभो त्वत्प्रसादं भजेयम् श्रीशूद्रास्त्वत्कथाधि श्रवणविरहिता आसतां ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्त शोचाम्यशान्तान् वृत्त्यर्थं ते यजन्तो बहुकथितमपि त्वामनाकर्णयन्तो दृप्ता विद्याभिजातैः किमु न विदधते तादृशं मा कृथा माम् पापोऽयं कृष्णरामेत्य विलपति निजं गूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नुतानि भ्राता मे वन्द्यशीलो भजति किल सदा विष्णुमेत्तं बुधांस्ते निन्दन्त्युच्चैर्हसन्ति त्वयि निहितमतिं तादृशं मा कृथा मां श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सुकृसु वाद्यङ्कितमरुणतनं यज्ञरूपं यजन्ते सेवन्ते तन्त्रमार्गैर्विलसदरिगदं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनाद्यैरिह कलिसमये मानुषास्त्वां भजन्ते सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यत्नैरेव मार्गैः चिरात्वत्प्रसादं भजन्ते जाताश्रेता कृतादा वपिः किल कलौ सम्भवं कामयन्ते दैवात् तत्रैव जातान् विषयविशरस्मैरा विभो वञ्चयास्मान् भक्तास्तावत् कलौ सुरुद्रमिलभुवि ततो भूरिशस्तत्र चोच्छैः कावेरीं ताम्रपर्णी मनुकिल कृतमालाञ्च पुण्यां प्रतीचीं हा मामप्येतदन्तर्भवमपि च विभो किञ्चिदञ्चद्र संत्वयि आशापाशैर्निबध्य भ्रमयन भगवन् पूरया त्वन्निषेवां दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राग्महीक्षित् परीक्षित् हन्तुं व्याकृष्णखड्गोऽपि न विनिहतवान् सारवेदी गुणां स्यात् त्वत्सेवाद्यासु सिद्ध्ये दशदिशन तथा त्वत्परे चैषाभिरुः यत्तु प्रागेव रोगादिभिरपहरते तत्र शिक्षयैनं गङ्गा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः एतान्यष्टाप्य यत्नान्यपि कलिसमये त्वत्प्रसाद प्रवृद्ध्या क्षिप्रं मुक्तिप्रदानेत्यभिदधुः ऋषयस्तेषु मां सज्जयेताः देवर्षीणां पितॄणामपि न पुनः वृणी किङ्करो वासभूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्वा निहित्वा तस्योत्पन्नं विकर्माप्यखिल मपनुदस्येव चित्तस्थितस्त्वं तन्मे पापोत्तापान्
पवनपुरपतेरुन्धि भक्तिं प्रणीयाः श्रीहरये नमः। नारायण अखिलगुरो भगवन्नमस्ते।